हाय फ्रेंड्स, देवश्रीज वर्ल्डमध्ये तुमचं स्वागत आहे। आज मी तुम्हाला श्री गणपती स्तोत्र म्हणून दाखवणार आहे। चला मग सुरुवात करूया। श्री गणेशाय नमः। नारद उवाच। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुर्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्ष गजवक्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र धूम्रवर्णं तटाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं य पठेन्दर न च विघ्नं भयं तस्य सर्वसिद्धिं करं प्रभो। विद्यार्थी लभते विद्या, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रा, मोक्षार्थी लभते गतिं। जपेत गणपतिस्तोत्रं षड्भिर्मासे फलं भवेत्। संवत्सरेण सिद्धिं च लभते नात्र संशया। अष्टभ्यो ब्राह्मणभ्यश्च लिखित्वाय समर्पये तस्य विद्या भवे सर्वा गणेशस्य प्रसादता। इति श्रीनारदपुराणे सङ्कटनाशनं श्रीगणेशस्तोत्र सम्पूर्णम्।